स्वलग्ने सावधान ॐ लक्ष्मीशो भुवनत्रये निवसतो देवान्मनुष्योऽर्घान् संस्थातुम् कर्णानिधे कर्णया मार्कण्डपुंसे यजो कौसल्यानि च कृपसम्भवो श्रेयस्य साधारणे जातश्रीरमनायकस्य जननम् देयादिदम् मङ्गलम् विख्यातम् भुवनत्रयम् वरदर्भग्नीकृतम् लीलया विश्वामित्रपराशवादिमनिविष्टः सन्निधानास्थितम् सीताराघवयोर्विवाहसमये हेयादिदम् मङ्गलम् सुलग्नाः सावधानाः सुमुहूर्ताः सावधानाः श्रीलक्ष्मीनारायण ध्यानात् सावधानाम् कोमलम् पार्वत्या च महेश्वरेण शिरसा सत्त्वम् इदम् सर्वदा नित्या पार्वे गौतमस्य वनिता शैला सुशीला कृता सीताराघवयोर्विवाह समये जयादिदम् मङ्गलम् सुलग्ना सावधाना सुमुहूर्तः सावधाना श्रीलक्ष्मीनारायणध्यानात् सावधाना कल्याणम् कमनीयको वरकरैराद्रक्षतारोहम् कन्यादान पुरःसरम् परिणये विप्राशिषानुग्रहम् कङ्कणबन्धनम् गजगुणम् माङ्गल्यसूत्रान्वितम् सीताराघवयोर्विवाहसमये धेयादिदम् मङ्गलम् सुलग्नाः सावधाना सुमुहूर्ताः सावधाना श्रीलक्ष्मीनारायणध्यानात् सावधाना श्रीराम जनकात्मजाम् सुरगुरोः प्रत्यमुखम् प्रामुखम् दोर्भ्याद्मञ्जलिमञ्जलेन वनिता मा पूज्यमुक्ता परैः नानारत्नविराजमानरचितम् पानीयतम् सागरम् सीताराघवयोर्विवाहसमये जयादिदम् मङ्गलम् सुलग्नाः सावधाना सुमुहूर्ताः सावधाना श्रीलक्ष्मीनारायणध्यानात् सावधाना श्रीरामः सह सीतया हुतहवे वैवाहिके साक्षिके भूत्वा जाहुरिमञ्जकम् निजकरग्राहम् प्रकोणे स्थितम् बाजाहोम पुरःसरम् परिणये विप्राशिषानुग्रहम् सीताराघवयोर्विवाहसमये धेयादिदम् मङ्गलम् सुलग्नाः सावधाना सुमुहूर्ताः सावधाना श्रीलक्ष्मीनारायणध्यानात् सावधाना देवलग्नम् सुदिनम् तदेव तारावलम् चन्द्रबलम् तदेव विद्याबलम् दैवबलम् तदेव लक्ष्मीपते तेऽङ्गिरुगम् स्मरामि सुमुहूर्ते सावधाना सुलग्ने सावधाना वस्त्राबन्धनमाचरध्वसुवरो सप्तापदम् रोहणम् ओमः कुम्भजलाभिषेक विधिवच्चोपासनानन्तरम् वृद्धाशीर्वचनानि पुण्यशुभदा सान्धरे दर्शनम् सीताराघवयोर्विवाहसमये तेजादिदम् मङ्गलम् सुलग्नाः सावधाना सुमुहूर्ताः सावधाना श्रीलक्ष्मीनारायणध्यानात् सावधाना सीताशरदे प्रणम्य जनका सारज्जया लोकिते अन्योन्यम् करपीडया रघुपते वर्धे समन्द्रस्थिते गौतव्या महतीमयोध्यनगरीम् तौ गत्वा महतीमयोध्यनगरम् सिंहासनारूढितौ एतौ दार्भव दम्पती प्रतिदिनम् कुर्यात् सदा मङ्गलम् सुलग्ना सावधाना सुमुहूर्ता सावधाना श्रीलक्ष्मीनारायणध्यानात् सावधानाग्रहाशुभफलावेशादयो राशयः नक्षत्राणि संयोजिकास्ति तिथयः तद्देवता